सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। एकदा लुण्टाकाः कश्चित् बौद्धभिक्षुम् आक्रामन् तम् एकस्मिन् वृक्षे बद्ध्वा तदीयम् अपहासं कुर्वन्तः ते तं हिंसितुम् आरब्धवन्तः। दण्डेन विद्यन्तः कर्णम् आकर्षन्तः ते विचित्रं मनोरञ्जनं प्राप्नुवन्ति स्म। तद्दृष्टवतः भिक्षोः नेत्रे अश्रुधारा पूर्णे जाते। लुण्टाकाः इतोपि सन्तोषेण अधीरः भिक्षुः वेदनयाः मरणात् च भीतः एषः रोदिति रोदनशीलः अयम् इति उपहासम् आरब्धवन्तः। तदा भिक्षुः उक्तवान्, वेदनायाः मरणात् च भीतः सन् अहं न रोदिमि, अहं भवतः निमित्तीकृत्य रोदिमि, भवतां विषये चिन्तयित्वा रोदिमि। आरोग्यवन्तः बुद्धिमन्तः भवन्तः अस्य देशस्य निर्मातारः, भवन्तः एव देशस्य भविष्यम्। एतादृशाः भवन्तः तत्कार्यं विहाय ईदृशेषु दुष्कार्येषु मग्नाः सन्तः जीवनं नाशयन्तः समाजकण्टकत्वं प्राप्य स्वर्णसदृशं जीवितं व्यर्थं कुर्वन्तः सन्ति खलु इति रोदिमि इति। तदा लुण्टकानां नेत्रेषु अश्रुधारा प्रवाहः दृष्टः। एतादृश्यां वेदनामय्यां स्थित्यामपि अयं भिक्षुः अस्मद्विषये चिन्तयति, अतः निश्चयेन अस्ति एतस्य हृदयम् उत्कृष्टम् इति मन्यमानाः ते तस्य भिक्षोः चरणयोः अपतन्। तं क्षमां सम्प्रार्थ्य तदीयाः शिष्याः जाताः ते।